अभिवादये अहमस्मि सिद्धिदात्री भारद्वाजः अत्र भवतां भवतीनां च स्वागतं दूरदर्शन वार्ता प्रसारणेस्मिन् अथ वार्ताः। सिलिकॉन वैली स्थलस्य यात्रायां संप्राप्तः प्रधानमंत्री नरेंद्र मोदी सैन होजे नगरे टेस्ला मोटर्स समवायस्य यात्रां व्यदधात्। टेस्ला समवायस्य मुख्य कार्यकारी अधिकारिणा इलोन मास्केन श्री मोदी सत्कृतः। अस्याम यात्रायां प्रधानमंत्रिणा समवायस्य विशेषेण नवीकरणीयोर्जा सम्बद्धाः कतिपयाः विशिष्ट आविष्काराः अवलोकिताः। तदनु प्रधानमंत्री टेस्ला समवाये कार्यनिरतान् भारतीयान् अमिलत्। टेस्ला समवायस्य मुख्य कार्यकारी अधिकारी अब्रवीत यत् एष समवायः अत्याधुनिक प्रविधि विषये कार्यमाचरति यस्मिन् सौरोर्जाम् अभिलक्ष्य विशिष्टावधानं प्रदीयते। समवायस्यास्य मुख्य कार्यकारी अधिकारिणा एलन मास्केन उक्तं यत् टेस्ला समवायस्य प्रविधे द्वारा भारतस्य ग्रामीण क्षेत्राणाम् आधारभूत सौविध्यानां संवर्धन दिशि भूयोपि साहाय्यम् अवाप्स्यते। विश्व पर्यटन दिवसावसरे छत्तीसगढ़ पर्यटन परिषदा संस्कृत शिक्षा समित्या च संभूय अस्य मासस्य षड्विंशे सप्तविंशे च दिनांकयोः राज्यस्य संस्कृति विभागस्य सभागारे संस्कृत श्लोकोच्चारण प्रतिस्पर्धा समायोज्यते। कार्यक्रमोयं त्रिषु स्तरेषु विभाजितोस्ति। प्रथमस्तरे षष्ठतः अष्टम वर्गाणां, द्वितीये स्तरे नवम दशम वर्गयोः अथ च तृतीये स्तरे एकादश द्वादश वर्गयोः छात्राः सहभागित्वं निर्वहन्ति। अस्य कार्यक्रमस्य उपान्त्य स्पर्धा गतदिने समायोजिता। अन्त्यस्पर्धा तु अद्य समायोज्यते। तत्र स्पर्धा विजेतारः एकस्मिन् कार्यक्रमे मुख्यमन्त्रिणा रमणसिंहेन सभाजयिष्यन्ति। अत्यन्त हर्षस्य विषयं यत् अद्य संस्कृति विभागतः संस्कृति पर्यटन विभागतः अत्र छत्तीसगढ़े संस्कृत श्लोक वाचन प्रतियोगितायाः आयोजनमपि कृतम्। अद्य सभागृहे चलति। सम्प्रति विद्यालयेभ्यः छात्राः अत्र आगताः, ते संस्कृतभाषायां श्लोकवाचनं कुर्वन्ति। अत्र संस्कृत अस्माकं देशस्य प्राचीना भाषा अस्ति। संस्कृत मध्ये एव भारतस्य संस्कृतिः वर्तते। कथ्यते भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा। अतः अद्य राज्यमाध्यमेन पर्यटन विभागतः संस्कृत श्लोकवाचनस्य प्रथमवारम् आयोजनं भवति। अग्रे आगामी वर्षे अपि अस्य भव्यरूपे अस्य आयोजनं भविष्यति अहं मन्ये। सम्प्रति द्रुतवार्ताः। प्रधानमन्त्रिणा नरेन्द्रमोदिना G4 शिखरसम्मेलनस्य शुभारम्भं विदधता। अस्मिन् सम्मेलने सम्मिलितान् नेतॄन् प्रति कृतज्ञता प्रकटिता। संयुक्तराष्ट्रसङ्घस्य सप्ततितम वर्षपूर्त्यवसरे श्रीमोदी सङ्घटने अस्मिन् परिष्कारस्य आवश्यकता सबलं प्रत्यपादयत्। G4 शिखरसम्मेलने जर्मनी राष्ट्राध्यक्षा अञ्जेना मार्केलः, जापान प्रधानमन्त्री शिन्जो आबे, ब्राजील राष्ट्रपति डिल्मा रोसेफश्च सहभागित्वं निर्वहन्। भारतं समेत्य एते चत्वारः देशाः G4 समूहस्य सदस्याः सन्ति। केन्द्रीयान्वेक्षण विभागेन गतदिने हिमाचलप्रदेशस्य मुख्यमन्त्रिणं वीरभद्रसिंहं विरुध्य आयादधिक सम्पत्ति सन्धारण प्रकरणे वादमेकं पञ्जीकारितमस्ति। शिमलास्थितं तस्य आवासं समेत्य राज्ये एकादशस्थानेषु सहसान्वीक्षणं विहितम्। केन्द्रीयमन्त्री जेपी नड्डा केन्द्रीयान्वेक्षण विभागेन वीरभद्रसिंहस्य आवासे विहितस्य सहसान्वीक्षणस्य अनन्तरं तस्य त्यागपत्र प्रदानार्थम् अध्यर्थयत्। वित्तीय साहाय्य प्रदानार्थं योजनायाः विषये जनानां मध्ये जागरूकता प्रसारणार्थं मुद्रा ऋण शिविराणां शुभारम्भः विहितः। सार्वजनिक क्षेत्रीयैः बैंकैः सम्पूर्ण्यपि देशे अक्टूबर मासस्य द्वितीय दिनांक पर्यन्तं शिविराणि आयोजयिष्यन्ते। बिहार विधानसभा निर्वाचनानां कृते लोक जनशक्ति पार्टीति दलेन एकादश प्रत्याशीनां तृतीया सूची प्रकाशिता। चिराग पासवानेन एषा सूची प्रकाशिता। बिहार विधानसभा निर्वाचनेषु प्रथमं वारं मतदानार्थं सुरक्षाबलानि ड्रोन इत्यस्य साहाय्यं आदास्यन्ति। भयमुक्त परिवेशे मतदानायोजनार्थं निर्वाचन आयोगेन सज्जताः प्रवर्त्यन्ते। भाजपा महामंत्री रामलालः गतदिने नवदिल्ल्यां दलाध्यक्षेण अमितशाहेन सम्पादितानां कार्याणां विषये अन्तर्जालतन्त्रमेकम् उद्घाटितवान्। अवसरेऽस्मिन् अमितशाहः उपस्थितो अवर्तत।
श्रीलंका देशस्य कूटमाले क्षेत्रे दुरापन्नायां भूस्खलन घटनायां मृतकानां संख्या समेध्य षण्मिता संजाता। मूसलाधार वृष्टि कारणात् भूस्खलनं संजातम्। यूएस ओपन प्रतिस्पर्धायां विजयानन्तरं सानिया मिर्जा मार्टिना हिंगिस इत्यनयोः युगलेन ग्वांगझू ओपन प्रतिस्पर्धा विजिता। वार्ता संस्करणमेतत् सम्पद्यते अधुना अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।